आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरदमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितां तेजसां पुञ्जं वायुराकाशमेव च प्रभुत्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्दुकपुष्पसङ्काशं हारकण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यलोककर्तारं महातेजःप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं श्रीविष्णुं जगतां नादं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् अमेषं मधुपानं च ह्यः करेति रवेद्दिने सप्तजन्म भवेत् रोगी जन्म जन्म दरिद्रता श्रीतैलमधुमांसानि ये चयन्ति रवेद्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति ॐ नमो सूर्यनारायणाय ॐ नमो सूर्यनारायणाय ॐ नमो